जगद्गुरुशङ्कराचार्य सराग लोक श्रीगणाधिपपञ्चरत् स लोक विरागिलोकपूजितम् सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्युतम् सरिसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् शुकादिमौ निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकनायकम् ज्वरादिरोगवारकं निराकृतासुरव्रजम् कराम्बुजोल्लसत्सृणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मनाम् सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम् रमाधवादिपूजितयमान्तकात्मसम्भवम् शमादिषड्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकम् ऋणामभीष्टदायकम् प्रणाम पूर्वकम् जनाः पठन्ति ये मुदायुताः भवन्ति ते विदाम् पुरः प्रगीत वैभवाजवात् चिरायुषोऽधिक श्रियः स सूनवो न इति जगद्गुरुशङ्कराचार्य श्रीसच्चिदानन्दशिवाभिनव नृसिंहभारती स्वामिरचितम् श्रीगणाधिप सम्पूर्णम्